ओम देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जहि परम सौभाग्यात् अद्य पुनः सह समयः आगतः यस्मिन् समये अहं कारक प्रकरणं पाठयामि। विशेष कारणवशात् पञ्चदिवसाः व्यतीताः, पञ्चदिनानि व्यतीतानि। एषु दिनेषु पाठः नैव जातः, किन्तु अद्य पुनः पाठः प्रारभ्यते इति महदमोदस्य विषयः। यथा भवन्तः जानन्ति एव यदिदानीं कारकप्रकरणे यद् षष्ठीप्रकरणं विद्यते तद् प्रकरणमेव इदानीं प्रचलति। अन्तिमे यानि सूत्राणि सन्ति, सूत्रत्रयं, तद् सूत्रं तानि सूत्राणि एव सूत्रत्रयमेव अवशिष्टम् आसीत्। अतः तानि सूत्राणि अद्य अहं पाठयामि। तत्र सूत्रमस्ति कृत्यानां कर्तरि वा। इदं सूत्रं कर्तृकर्मणोः कृति इत्यनेन सूत्रेण यत्र षष्ठी प्राप्ता भवति तस्याः षष्ठ्याः अनेन सूत्रेण विकल्पः विधीयते यद् कर्तरि वा षष्ठी। कर्तरि अर्थात कर्तृकर्मणोः कृत इत्यनेन सूत्रेण यत्र कर्तरि कर्मणि च षष्ठी प्राप्ता भवति तत्र अनेन सूत्रेण कर्तरि कर्तृवाचके पदे विकल्पेन षष्ठी विधीयते। कुत्र विधीयते? अस्य सूत्रस्य निमित्तं किमस्ति? विधेयं तु अस्ति विकल्पेन षष्ठी विधानं, किन्तु निमित्तं किमस्ति? यत् निमित्तम् आदाय अनेन सूत्रेण षष्ठी विधीयते, तो तत्र निमित्तत्वेन उपात्तं वर्तते अस्मिन् सूत्रे यद् कर्तरि इति। कर्तरि इति सप्तम्यन्तं पदं विद्यते कर्तरि इति। अतः कर्तरि कर्तृवाचके पदे षष्ठी विभक्ति भवति। कुत्र भवति? तो कृत्यानाम् अर्थात कृत्य प्रत्ययेन निष्पन्नं यत् सिद्धारूप क्रियावाचकं पदं। पुनः श्रूयताम्। कृत्य प्रत्ययेन निष्पन्नं यत् सिद्धारूप क्रियावाचकं पदं तद पद घटितं यद वाक्यं तस्मिन् वाक्ये कृत्य प्रत्यय प्रकृतिभूतः यः धातुः तद्धात्वर्थ क्रिया निरूपितं यत् कर्तृकारकं तस्मिन् कर्तृकारके षष्ठी विभक्तिः विकल्पेन भवति। कृत्य प्रत्ययेन निष्पन्नं यत् सिद्धारूप क्रियावाचकं पदं तद पद घटितं यद वाक्यं तस्मिन् वाक्ये कृत्य प्रत्यय प्रकृतिभूत धात्वर्थ क्रिया निरूपितं यत् कर्तृवाचकं पदं तस्मात् पदात् षष्ठी विभक्तिः विकल्पेन भवति। यथा उदाहरणमस्ति अस्य सूत्रस्य यत् मया मम वा सेव्यो हरिः। मया मम इति वा सेव्यो हरिः, तो विकल्पेन अत्र षष्ठी जाता। मम सेव्यः हरिः, तो मम सेव्यः हरिः इत्यत्र शिव धातोः ण्यत् कर्मणि ण्यत् प्रत्यये कृते सति सेव्यः इति सिद्धारूप क्रियावाचकं पदं निष्पद्यते। तो सेव्यः इति यत् सिद्धारूप क्रियावाचकं पदं तद पद घटितं वाक्यमस्ति मम सेव्यो हरिः इति। अस्मिन् वाक्ये कृत प्रत्यय प्रकृतिभूतः यः धातुः शिव धातुः तद्धात्वर्थ क्रिया निरूपितं यत् कर्तृवाचकं पदं इस्मद् पदं तस् इस्मद् पद कर्तृवाचकात् इस्मत् पदात् षष्ठी विभक्तिः। यदा षष्ठी विभक्तिः तदा अस्मद् शब्दे
षष्ठ्याः एकवचने मम इति रूपं भवति। तो मम सेभ्यः हरिः, अस्मिन् वाक्ये हरिः यद् पदम् उपात्तं वर्तते तद् हरिः पदं कर्मवाचकं। यतः शिवधातोः यः यत् प्रत्ययः विद्यते तेन सः यत् प्रत्ययः कर्मणि रूपे अर्थे जातः, कर्मणि रूपे अर्थे विहितः, अतः तेन यत् प्रत्ययेन कर्मरूपार्थस्य उक्तत्वात् कर्मणि षष्ठी न प्राप्ता भवति, किन्तु कर्तरि षष्ठी प्राप्ता अस्ति। तस्याः प्राप्तायाः षष्ठ्याः अनेन सूत्रेण विकल्पः क्रियते, षष्ठी विकल्पेन विधीयते। अतः यस्मिन् पक्षे षष्ठी विभक्तिः भवति तस्मिन् पक्षे मम सेभ्यः हरिः, यस्मिन् पक्षे न षष्ठी विभक्तिः भवति तस्मिन् पक्षे हेतुत्वात् तृतीया विभक्तिः भवति, मया सेभ्यः हरिः इति। अत्र भवन्तः विचारयन्तु, यद् यावन्तः अपि कृत्यप्रत्ययाः सन्ति, यैः सूत्रैः कृत्यप्रत्ययानां विधानं भवति, तेषु सूत्रेषु तयोरेव कृत्यर्थखलर्थाः इति सूत्रस्य अधिकारः विद्यते, भावकर्मणोः इत्यस्य अधिकारः विद्यते। यतः भावकर्मणोः इत्यस्य अधिकारः विद्यते कृत्य प्रत्यय विधायक सूत्रेषु, अतः तैः सूत्रैः सकर्मकेभ्यः धातुभ्यः कर्मणि प्रत्ययाः विधीयन्ते, अकर्मकेभ्यः धातुभ्यः कर्तरि अथ च भावे प्रत्ययाः विधीयन्ते इति अस्ति व्यवस्था। न हि सर्वेभ्यः धातुभ्यः सर्वे प्रत्ययाः भवन्ति, किन्तु तत्र व्यवस्था अस्ति यद् सकर्मकेभ्यः धातुभ्यः कर्मणि प्रत्ययाः भवन्ति, अकर्मकेभ्यः धातुभ्यः भावे कर्तरि प्रत्ययाः भवन्ति। यतः इदं सूत्रं कृत्यानां कर्तरि इदं सूत्रं कर्तृकर्मणोः कृति इति सूत्रस्य अपवादभूतोऽयं विद्यते। अतः निश्चप्रचमेव अस्य सूत्रस्य उदाहरणं सकर्मक धातु घटित वाक्यमेव भविष्यति। यतोहि अकर्मक धातुभिरस्थले कर्मणि कर्म प्रयोगः एव न भवति, अकर्मक धातु समभिव्याहारे कर्मवाचकं पदमेव न भवति, कर्मवाचक पदाभावे कर्तृकर्मणोः कृति इत्यनेन कर्मणि षष्ठ्याः प्राप्तिरेव न भविष्यति। पुनः कर्तरि षष्ठी विधानं निरर्थकं स्यात्। एतावता इदन्निश्चीयते यद् अनेन सूत्रस्य उदाहरणं निश्चप्रचमेव सकर्मक धातुपद घटितं क्रिया यद् सकर्मक धातुपद घटितं वाक्यम एव भविष्यति, न तो अकर्मक धातु निष्पन्न सिद्धारूप क्रियावाचक पद घटितं वाक्यम नैव भविष्यति। एवं सति किम आयातं यद् अनेन अस्मिन् सूत्रे कर्तरि इत्यस्य कर्तरि इत्यत्र कर्तरि इति पदस्य ग्रहणं किमर्थं कृतं? यतोहि कर्तृकर्मणोः कृति अनेन अस्मिन्नपि सूत्रे अनविहिताधिकारः विद्यते। यदा अनविहिताधिकारः स्वीक्रियते तदा कर्तृकर्मणोः कृति इत्यनेनापि सूत्रेण अनुक्ते कर्तरि अनुक्ते कर्मणि च षष्ठी विभक्तेः विधानं करिष्यति। एवं रीत्या यदा कस्मादपि सकर्मक धातोः कृत्य संज्ञकः प्रत्ययः विधीयते
तदकृत्य संज्ञकेन प्रत्ययेन निष्पन्नम यद सिद्धा रूप क्रियावाचकम पदम तद पद घटितम यद कर्तृवाचकम पदम यच्च कर्मवाचकम पदम। तो कर्मणः यतः उक्तत्वात् कर अगत्या अवशिष्टात् कर्तरि एव षष्ठी विभक्तेः भविष्यति। कर्मणि षष्ठी विभक्तेः प्राप्तिरेव नास्ति। अतः यदा कर्तरि एव षष्ठी विभक्तिः न तु कर्मणि तदा अस्मिन् सूत्रे कर्तरि ग्रहणस्य कर्तरि इति पदस्य यद् ग्रहणं कृतं तस्य न किमपि प्रयोजनं प्रतिभाति इति मत्वा इति पूर्वपक्षं मनसि निधाय दीक्षितेन कथयति शंकां करोति यद् कर्तरीति किम्। तत्र उदाहरणं दत्तं कर्तरीति किम् इत्यस्य ज्ञेयो माणवकः सामनां। ज्ञेयो माणवकः सामनाम् इत्यत्र गायतीति ज्ञेयः गै धातोः गायतीति ज्ञेयः इति गै धातोः भव्य ज्ञेय प्रवचन इत्यादि सूत्रेण कर्तरियत प्रत्ययः। अतः ज्ञेय शब्दः कर्तरियत प्रत्ययेन निष्पन्नः एव। अतः अत्र ही ज्ञेय धातोः कर्म विद्यते सामनाम इति सामनवाचकं यद् पदं तत् अस्मिन् वाक्ये कर्मवाचकं पदम्। यदि अस्मिन् सूत्रे कर्तरि न स्यात् कर्तरिति पदं न स्यात् मात्र इदमेव सूत्रस्वरूपं स्यात् कृत्यानां वा तदा सूत्रस्य अयमेव अर्थः निष्पद्येत् यद् कृत्यसंज्ञकाः ये प्रत्ययाः तद प्रत्ययेन निष्पन्नं यद् सिद्धारूपक्रियावाचकं पदं तत्पद घटितं यद् वाक्यं तस्मिन् वाक्ये कृत्य प्रत्यय प्रकृतिभूत धात्वर्थ क्रिया निरूपितं यत् कर्म यच्च कर्ता यश्च कर्ता तस्मिन् कर्मणि कर्तरि षष्ठी विभक्ति सामान्यतया कर्मणि अपि षष्ठी स्यात्। अत्र हि अत्र किं यत् प्रत्ययः कृत्य संज्ञकः प्रत्ययः यत् प्रत्ययः विद्यते तेन प्रत्ययेन निष्पन्नं सिद्धारूप क्रियावाचकं पदं ज्ञेय इति पदं तत्पद घटितं वाक्यं माणवकः सामनां ज्ञेयः इति वाक्यं तद्वाक्य घटकीभूतः यः सिद्धारूप क्रियावाचकं पदं ज्ञेय इति तत् प्रकृतिभूतायः धातुः गै धातुः तद्धात्वर्थ क्रिया निरूपितं कर्मवाचकं पदं सामन इति पदं तस्मिन् पदेपि विकल्पेन षष्ठी स्यात्। अतः सूत्रे कर्तरि ग्रहणं कर्तव्यं। यदा सूत्रे कर्तरि ग्रहणं क्रियते तदा सामनाम् इत्यस्मिन् पदे विकल्पेन षष्ठी नैव भवति। यतोहि कारणमस्ति यद् गै धात्वर्थ क्रिया निरूपितं कर्मत्वं विद्यते सामनिति शब्दे न तु गै धात्वर्थ क्रिया निरूपितं कर्तृत्वं। कर्तृत्वं तु तत्र विद्यते यः गायनं करोति। माणवके कर्तृत्वं विद्यते माणवकः सामनां ज्ञेयम् अर्थात गायनं करोति। तो अत्र ही कर्मवाचकं पदं सामनिति पदं अस्मिन् पदे विकल्पेन षष्ठी न स्यात्। एतदर्थं सूत्रे कर्तरि ग्रहणं कर्तव्यम्। तदेव उक्तं कर्तरीति किं ज्ञेयः माणवकः सामनामिति माणवकः सामनां ज्ञेयः।
अत्र कर्तरि यत् विधानात् अनविहितं भाव्यगे इति कर्तरि यत् विधानात् अविहितं कर्म व्याख्यानं करोति। यद् गेयः इत्यस्मिन् पदे भाव्यगेय इत्यनेन सूत्रेण कर्तरि यत् प्रत्ययस्य विधानमस्ति अतः कर्मणः अनुक्तत्वात् अत्र कर्मणि षष्ठी प्राप्ता सा षष्ठी विकल्पेन मा भूत् कर्तृकर्मणोः कृति इत्यनेन नित्या षष्ठी नित्येन षष्ठी स्यात् एतदर्थं सूत्रे कर्तृग्रहणं कर्तव्यम्। द्वितीयम् अग्रिमं यद् व्याख्यानं करोति तद् व्याख्यानस्य या पृष्ठभूमिः विद्यते तस्याः पृष्ठभूमेः श्रवणं पूर्वम् अवश्यमेव कर्तव्यम्। तदैव तद् वाक्यस्य यद् रहस्यं विद्यते तद् वाक्यस्य यत् तात्पर्यं विद्यते तत् तात्पर्यस्य ज्ञानं भविष्यति। अथ च दीक्षितेन यत् तात्पर्येण तद्वाक्यम् उपात्तं दीक्षितेन यदभिप्रायेण इयं पंक्तिः प्रदर्शिता तत्प्रदर्शितायाः पंक्तेः तदैव सम्यक् ज्ञानं भविष्यति यदा पूर्वं भवन्तः पृष्ठभूमिं श्रोष्यन्ति। अतः पूर्वमहं पृष्ठभूमिम् उपस्थापयामि अस्याः पंक्तेः। भवन्तः स्वपुस्तके पश्यन्तु यद् वाक्यं विद्यते नेतव्या ब्रजं गावः कृष्णेन कृष्णेन ब्रजं गावः नेतव्याः इदं वाक्यमस्ति। कृष्णेन ब्रजं गावः नेतव्याः। अत्र हि णीय प्रापणे धातुः विद्यते। अस्मिन् वाक्ये धातुः कः धातुः अस्ति? णीय प्रापणे इति धातुः विद्यते। णीय प्रापणे इत्यस्मात् धातोः यदा तव्यत् प्रत्ययः क्रियते तदा नेतव्यः अथवा नेतव्यम् अथवा नेतव्या। तो अर्थात णीय प्रापणार्थक णीय धातोः तव्यत् प्रत्यय कृते सति नेतव्य इति सिद्धारूप क्रियावाचकस्य पदस्य निर्वचनं जायते। विचारयन्तु यद् णीय प्रापणार्थकः यः णीय धातुः विद्यते सा णीय धातुः द्विकर्मकेषु परिगणिता विद्यते। अकथितं च इत्यस्मिन् सूत्रे या कारिका प्रदर्शिता तस्यां कारिकायां णीय धातोः परिगणनं कृतं विद्यते। अतः णीय धातु समभिव्याहारे अकथितं च इत्यनेन सूत्रेणापि कर्म संज्ञा भवति। अथ च कर्तुरीप्सिततमं कर्म इत्यनेनापि इति सूत्रेणापि कर्म संज्ञा भवति। अत्र हि कृष्णेन ब्रजं गावः नेतव्याः। विचारयन्तु यदत्र अस्मिन् वाक्ये गावः इत्यपि कर्मवाचकं पदम् अथ च व्रज इत्यपि कर्मवाचकं पदम्। तत्र व्रज यद् कर्मवाचकं पदं तत् कर्मवाचकं पदं कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण कर्म संज्ञा जाता। गाव इति पदस्य गो इति पदस्य कर्म संज्ञा अकथितं च इति सूत्रेण भवति। यथा अजां ग्रामं नयति तथैव ब्रजं गावं नयति। तो ब्रजं गावं नयति इत्यत्र देवदत्तः ब्रजं गावं नयति। अत्र हि ब्रज इत्यस्य पदस्य कर्म संज्ञा अकथितं च इत्यनेन ब्रज इत्यस्य पदस्य कर्म संज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण अथ च गोपदस्य कर्म संज्ञा अकथितं च इत्यनेन सूत्रेण भवति। यत्र कर्म यस्मिन् वाक्ये
कर्मद्वयस्य प्रयोगः, कर्मद्वयस्य उच्चारणं विद्यते। अर्थात कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण यस्य कर्म संज्ञा जाता तत्कर्मवाचकस्य पदस्य, अकथितञ्च इत्यनेन सूत्रेण यस्य कर्म संज्ञा जाता तत्कर्मवाचकस्य पदस्य। यदा पदद्वयस्य उपादानं भवति, कर्मद्वयस्य उपादानं भवति, तदा विचारणीयं विद्यते यदा कर्मणि प्रत्ययः कर्मद्वय समभिव्याहारे कस्मिन् कर्मणि प्रत्ययः भवति। तत् इति विचारणायाम् एका कारिका उक्ता यद् प्रधान कर्मणि आख्ये लादीनाहु दुकर्मणाम् अप्रधाने दुहादीनाम् ण्यन्ते कर्तुश्च कर्मणः। अप्रधाने दुहादीनाम् अर्थात अकथितञ्च इत्यनेन सूत्रेण यस्य कर्म संज्ञा भवति तस्मिन् कर्मणि एव प्रत्ययाः भवन्ति यत्र उभयोः समभिव्याहारः। अस्मिन् वाक्ये कृष्णेन व्रजं गावः नेतव्याः इत्यस्मिन् वाक्ये कर्मद्वयं विद्यते। एकं कर्मवाचकं पदं व्रजीति पदं, द्वितीयं कर्मवाचकं पदं गो इति पदं। तत्र गो इति यत् कर्मवाचकं पदं विद्यते तस्य कर्मत्वस्य कारणमस्ति अकथितञ्च इति सूत्रम्। अतः अकथितञ्च इत्यनेन सूत्रेण कर्मसंज्ञायाः जातत्वात् अप्रधान कर्म इति। अप्रधान कर्म यदा जातं गो इति पदम् अप्रधान कर्मत्वेन व्यवहृतं यदा गो इति पदं व्यवहारभूतं भवति गो इति पदं, तदा कर्मणि णी धातोः यदा कर्मणि तव्यत् प्रत्ययः तदा अप्रधाने कर्मणि गोरूप कर्मणि तव्यत् प्रत्ययः भविष्यति। अतः तव्यत् प्रत्ययेन गोरूप कर्मणः उक्तत्वात् उक्ते कर्मणि प्रथमा अतएव गावः इत्यत्र प्रथमान्तत्व गावः इति प्रथमान्तत्वेन उपात्तं। यतः कर्मानुसारिणी क्रिया भवति तो गावः इति प्रथमान्तत्वेन उपात्तं प्रथमायाः बहुवचन रूपम्, अतः नेतव्याः इति प्रथमायाः बहुवचन रूपम्। एषा स्थितिः अस्ति अस्य वाक्यस्य। अत्र हि कर्तृकर्मणोः कृति इत्यनेन सूत्रेण